சாத்தியமே இல்லை, இனி நடக்கவே நடக்காது என்று நினைத்த காரியங்கள் கூட பிரம்மாண்டமாக நடத்தி தரக்கூடிய நரசிம்ம பெருமானோட மந்திரத்தை இன்றைய பதிவில் பார்க்க போகின்றோம். ஒரு முறை காதால் கேட்டாலே உச்சக்கட்ட பலன் கிடைத்துவிடும். பதிவுக்குள்ள போறதுக்கு முன்னாடி இதுதான் முதல் முறையா நம்ம சேனலுக்கு வந்திருந்தா சப்ஸ்கிரைப் பட்டனை கிளிக் பண்ணுங்க. தினந்தோறும் உபயோகமான ஆன்மீக பதிவுகளை பெற நோட்டிபிகேஷன்ல இருக்கிற பெல் ஐக்கானை கிளிக் பண்ணுங்க. இந்த வீடியோவை லைக் பண்ணுங்க. ஓம் நாரத உவாச்ச இந்திராதிதேவ விருந்தேஷ ஈಢ்யேஸ்வர ஜகத்பதே महाविष्णोर्नृसिंहस्य कवचं ब्रूहि मे प्रभो यस्य प्रपठनात् विद्वान् त्रैलोक्यविजयी भवेत्। ब्रह्म उवाच शृणु नारद वक्ष्यामि पुत्रश्रेष्ठतपोधनः कवचं नरसिंहस्य त्रैलोक्यविजयी भवेत्। स्रष्टाहं जगतां वत्स पठनाद्धारणात्यतः लक्ष्मीर्जगत्त्रयं पादि संहर्ता च महेश्वरः पठनाद्धारणाद्देव बहवश्च चिकीश्वराः। ब्रह्ममन्त्रमयं वक्ष्ये भ्रान्त्यादिविनिवारकम् यस्य प्रसादात् दुर्वासास्त्रैलोक्यविजयी भवेत्। पठनाद्धारणात्यस्य शास्ता चक्रोधभैरवः त्रैलोक्यविजयस्यास्य कवचस्य प्रजापतिः ऋतिश्छन्दस्तु गायत्री नृसिंहो देवता विभुः चतुर्वर्गे च शान्तौ च विनियोगः प्रकीर्तितः। श्रौं बीजं मे शिरः पादु चन्द्रवर्णो महामनुः। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। द्वात्रिंशदक्षरो मन्त्रो मन्त्रराजः सुरद्रुमः कण्ठं पादु ध्रुवं क्षौरं हृद्भगवते चक्षुषी मम। नरसिंहाय च ज्वाला मालिने पादुकर्णकं दीप्तदंष्ट्राय च तथा अग्निनेत्राय नासिका सर्वरक्षोघ्नाय तथा सर्वभूतहिताय च सर्ववज्रविनाशाय दह दह पदद्वयं रक्ष रक्ष वर्म मन्त्रः स्वाहा पादुमुखं मम। धारादिरामचन्द्राय नमः पादु हृदं मम। क्लीं पायात् पार्श्वयुग्मं च धरो नमः पदं ततः नारायणाय नाभिं च आं ह्रीं क्रों क्ष्रौं च हूं फट्। षटक्षरः कटिं पादु ॐ नमो भगवते पदं वासुदेवाय च पृष्ठं क्लीं कृष्णाय उरुद्वयं क्लीं कृष्णाय सदा पादु जानुनी च मनूत्तमः। क्लीं क्लौं क्लीं श्यामलाङ्गाय नमः पायात् पदद्वयं श्रौं नृसिंहाय श्रौं ह्रीं च सर्वाङ्गं मे सदावतु। इति ते कथितं वत्स सर्वमन्त्रौकविग्रहं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुपूजां विधायाथ गृह्णीयात् कवचं ततः सर्वपुण्ययुतो भूत्वा सर्वसिद्धियुतो भवेत्। शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः। इति श्रीब्रह्मसंहितायां सप्तदशोऽध्याये त्रैलोक्यविजयं नाम ஸ்ரீ நிருசிம்ம கவச்சம். சாக்ஷாத் அந்த பிரம்மதேவரே நாரதரிடம் நரசிம்ம பெருமானின் சக்தியை புகழ்பாடிய அற்புதமான ஸ்தோத்திரம் இது. இன்று ஒரு முறை காதால் கேட்டால் கூட இனி நடக்கவே நடக்காது, சாத்தியமே இல்லை என்று நினைத்த விஷயங்கள் கூட பிரம்மாண்டமாகவும் அற்புதமாகவும் நடக்கும், உச்சக்கட்ட பலன் கிடைக்கும். அப்படிப்பட்ட இந்த சக்தி வாய்ந்த நரசிம்ம பெருமானோட ஸ்தோத்திரத்தை உங்களுக்கு தெரிஞ்ச எல்லாருக்கும் கட்டாயம் பகிருங்க. இந்த வீடியோவை லைக் பண்ணுங்க. நாளைக்கு மற்றொரு பதிவில் சந்திப்போம். ஹரிஹி ஓம். மகா பெரியவா போற்றி.